ओम श्री परमात्मने नमः अधशष्टो अध्यायः श्री भगवद्वाच अनाश्रितं कर्मफलं कार्यं कर्म करोत्यहः सन्न्यासी च योगी च न निरग्निर्न च प्रियः यम् सन्न्यासमिति प्राहुर्योगम् तम् विद्धि पाण्डव नैह सन्न्यस्तसङ्कल्पो योगी भवति कश्चन आरुरुक्षोर्मुनेर्योगम् कर्म कारणमुच्यते योगारूढस्य तस्यैव यदा यदार्हिनेन्द्रियार्थेषु न धर्मस्वनुषजते सर्वसङ्कल्पसन्न्यासी योगारुढस्तदोच्यते उद्धरेलात्मनात्मानम् नात्मानमवसादे आत्मैव ह्यात्मनो बन्धुः आत्मैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य हेनात्मैवात्मना जितः महात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तदामानापमानयो ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समलोष्टाश्मकाञ्चनः सुहृन्मित्रायुनासीन मध्यस्तद्वेषबन्धुषु

नात्युच्छ्रितम् नातिनीचम् चैलाजिनकुशोत्तरम् तत्रैकाग्रम् मनः कृत्वा युञ्जात् योगमात्मविशुद्धये समङ्काय शिरोग्रीवम् धारयन्न स्थिरः सम्प्रेक्ष्य नासिकाग्रम् स्वम् निशश्चादवलोकयन् प्रशान्तात्मा विगतभीर स्थितः मनःसंयम्यवच्चित्तो युक्त आसीत मत्परः युञ्जन्नेवम् सदात्मानम् योगी नियतमानसः शान्तिम् निर्वाणपरमा मत्संस्थामधिगच्छति नाद्यश्नतस्तु योगोऽस्ति न चैकान्तमनश्नतः न चातिस्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्ववग्ना भवोधस्य योगो भवति यदा विनियतं चित्तं आत्मन्ने वावतिष्ठते सर्वकामेभ्यो युक्त इति तदा यथादीपो दिवातस् को नेतते सोपमा योगिनो यद चित्तस्य युञ्जतो योगमात्मनः यत्रो परमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्न आत्मनितुष्यति सुघमात्यन्ति कम

सोक्तव्यो योगो निर्विण चेत संकल्प प्रभवान् काम त्यक्वा सर्वा विनियम्य समत शनै शनैरुपरमे बुद्ध्या धृतिगृहतया संस्थम् मनः कृत्वा न किञ्चिदपि चिन्तये यतो यतो निश्चरति मनश्चञ्चलमस्थिरम् ततस्ततो नियम्यैतत् आत्मन्येववशं नयेत् प्रशान्तमनसम् हेनम् योगिनम् सुखमुत्तमम् उपैति शान्तरजसम् ब्रह्मभूतमकल्मषम् वृञ्जननेवम सनातमानं योगी विगतकर्मशः सुखेना ब्रह्मसंस्पर्शं प्रत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः

आत्म उपम्येन सर्वत्र समम् पश्यति योऽर्जुन सुखम् वा यदि वा दुःखम् स योगी परमो मतः अर्जुन उवाच योऽयम् योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहम् न पश्यामि चञ्चलत्वात् स्थितिम् स्थिराम् चञ्चलम् हि मनः कृष्णप्रमातिबलवद्दृढम् तस्याहम् निग्रहम् मन्ये वायोरिवसुदुष्करम् श्रीभगवानुवाच असंशयम् महाबाहो मनो दुर्निग्रहम् चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते असंयतात्मनायोगो दुष्प्राप इति मे मतिः वश्यात्मना तु यतता शक्यो वाप्तुमुपायतः अर्जुन उवाच अयति श्रद्धयोपेतो योगाच्चलितमानसः अप्राप्य योगसंसिद्धिम् काम् कृष्ण गच्छति कश्चिन्नो भयविभ्रष्टश्चिन्नाभ्रमिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पथि संशयं संशयम् पृष्ण चेत्तुमर्हस्य शेषतः वदन्यः संशयस्यास्य चेत्तानयुपपद्यते श्रीभगवानुवाच पार्थनैवेहनामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चिद्दुर्गतिम् ता प्रगच्छति प्राप्य पुण्यकृतान् लोकान् उषित्वा शाश्वती समाः शुचीनाम् श्रीमताङ्गेः योगभ्रष्टोऽजायते अथवा योगिनामेव कुले भवति धीमना दुर्लभतरम लोके जन्म यदीदृशम त्र तम बुद्धि संयोग लभते पौर्वेक यतते चततो भूय संसिध कुरुनंदन पूर्वाभ्यास नैव ह्रीयते यवशो सहा जिज्ञासुरपि योगस्य शब्दब्रह्मातिवर्तते प्रयत्नार्जतमानस्तु योगी संशुद्धकिल्बिषः अनेकजन्मसंसिद्धस्ततो यातिपराङ्गतिम् तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽमतोऽधिकः भ्यश्चाधिको योगी तस्माद्योगी भवार्जुन योगिनामपि सर्वेषाम् मद्गतेनान्तरात्मना श्रद्धावान् भजते यो माम् समे युक्ततमो मतः हरि ओम् तत्सदिति श्रीमद्भगवद्गीतासु ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे आत्मसंयमयोगोनाम् षष्ठोऽध्यायः श्रीकृष्णार्पणमस्तु हरये नमः हरये नमः हरये नमः